षट्त्रिंशः सर्गः अङ्गुलीयकप्रदानम् भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रश्रितम् वाक्यम् सीता प्रत्ययकारणात् वानरोऽहम् महाभागे दूतो रामस्य धीमतः रामनामाङ्कितम् चेदम् पश्य देव्यङ्गुलीयकम् प्रत्ययार्थम् तवानीतम् तेन दत्तम् महात्मना समाश्वसिः भद्रम् ते क्षीणदुःखपलाह्यसि गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषणम् भर्तारमिव सम्प्राप्तम् जानकी मुदिताभवत् चारु तद्वदनम् तस्याः ताम्रशुक्लायते क्षणम् बभूव हर्षोदग्रम् च राहुमुक्त इवोडुराट् ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता परितुष्टा प्रियम् कृत्वा प्रशशंस महाकपिम् विक्रान्तस्त्वम् समर्थस्त्वम् प्राज्ञस्त्वम् वानरोत्तमा येनेदम् राक्षसपदम् त्वयैकेन प्रदर्शितम् शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः न हि त्वाम् प्राकृतम् मन्ये वानरम् वानरर्षभा यस्य ते नास्ति सन्त्रासो रावणान्नापि सम्भ्रमः अर्हसे च कपिश्रेष्ठ मया समभिभाषितुम् यद्यसि प्रेषितस्तेन रामेण विदितात्मना प्रेषयिष्यति दुर्धर्षो रामो न ह्यपरीक्षितम् पराक्रममविज्ञाय मत्सकाशम् विशेषतः दिष्ट्या स कुशली रामो धर्मात्मा सत्यसङ्गरः लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः कुशली यदि काकुत्स्थः किम् न सागरमेखलाम् महीम् दहति कोपेन युगान्ताग्निरिवोत्थितः अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे ममैव तु न दुःखानाम् अस्ति मन्ये विपर्ययः कच्छिन्न व्यथितो रामः कच्छिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः कच्छिन्न दीनः सम्भ्रान्तः कार्येषु च न मुह्यति कच्चित् पुरुषकार्याणि कुरुते नृपते सुतः द्विविधम् त्रिविधोपायम् उपायमपि सेवते विजिगीषु सुहृत् कच्चिन् मित्रेषु च परन्तपः कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः कच्चिदाशास्ति देवानाम् प्रसादम् पार्थिवात्मजः कच्चित् पुरुषकारम् च दैवम् च प्रतिपद्यते कच्चिन्न विगतस्नेहः विवासान्न मयि राघवः कच्चिन्माम् व्यसनादस्मात् मोक्षयिष्यति राघवः सुखानामुचितो नित्यम् असुखानामनूचितः दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति कौसल्यायास्तथा कच्चित् सुमित्रायास्तथैव च अभीक्ष्णम् श्रूयते कच्चित् कुशलम् भरतस्य च मन्निमित्तेन मानार्हः कच्चिच्छोकेन राघवः कच्चिन्नान्यमना रामः कच्चिन्माम् तारयिष्यति कच्चिदक्षौहिणीम् भीमाम् भरतो भ्रातृवत्सलः ध्वजिनीम् मन्त्रिभिर्गुप्ताम् प्रेषयिष्यति मत्कृते वानराधिपतिर्श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैः वृतो दन्तनखायुधैः कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्छरजालेन राक्षसान् विधमिष्यति रौद्रेण कच्चिदस्त्रेण रामेण निहतम् रणे द्रक्ष्याम्यल्पेन कालेन रावणम् ससुहृज्जनम्
कच्चिन्न तद्धेम समानवर्णम् तस्याननम् पद्मसमानगन्धी मया विना शुष्यति शोकदीनम् जलक्षये पद्ममिवातपेन धर्मापदेशात्यदतश्च राज्यम् माम् चाप्यरण्यम् न यतः पदातिम् नासीद्व्यथा यस्य नभीर्न शोकः कच्चित् स धैर्यम् हृदये करोति न चास्य माता न पिता च नान्यः स्नेहाद्विशिष्टोऽस्ति मया समो वा तावत्त्वहम् दूतजिजीविषेयम् यावत् प्रवृत्तिम् शृणुयाम् प्रियस्य इतीव देवी वचनम् महार्थम् तम् वानरेन्द्रम् मधुरार्थमुक्त्वा श्रोतुम् पुनस्तस्य वचोभिरामम् रामार्थयुक्तम् विरराम रामा सीताया वचनम् श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमादाय वाक्यमुत्तरमब्रवीत् न त्वाम् इहस्थाम् जानीते रामः कमललोचनः तेन त्वाम् नानयत्याशु शचीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यम् क्षिप्रमेष्यति राघवः चमूम् प्रकर्षन् महतीम् हरिवृक्षगणसङ्कुलाम् विष्टम्भयित्वा बाणोघैः अक्षोभ्यम् वरुणालयम् करिष्यति पुरीम् लङ्काम् काकुत्स्थः शान्तराक्षसाम् तत्र यद्यन्तरा मृत्युः यदि देवाः सहासुराः स्थास्यन्ति पथि रामस्य सतानपि वधिष्यति तवादर्शनध्येनार्ये शोकेन स परिप्लुतः न शर्म लभते रामः सिंहार्दित इव द्विपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दर्दुरेण च ते देवी शपे मूलफलेन च यथा सुनयनम् वल्गु बिम्बोष्ठम् चारुकुण्डलम् मुखम् द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितम् क्षिप्रम् द्रक्ष्यसि वैदेही रामम् प्रस्रवणे गिरौ शतक्रतुमिवासीनम् नाकपृष्ठस्य मूर्धनि न मांसम् राघवो भुङ्क्ते न चापि मधुसेवते वन्यम् सुविहितम् नित्यम् भक्तमश्नाति पञ्चमम् नैव दंशान्न मशकान् न कीटान्न सरीसृपान् राघवोपनयेद्गात्रात्वत् गतेनान्तरात्मना नित्यम् ध्यानपरो रामो नित्यम् शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशम् गतः अनिद्रः सततम् रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुराम् वाणीम् व्याहरन् प्रतिबुध्यते दृष्ट्वा फलम् वा पुष्पम् वा यद्वान्यत् सुमनोहरम् बहुशोहा प्रियेत्येवम् श्वसंस्त्वाम् अभिभाषते स देवि नित्यम् परितप्यमानः त्वामेव सीतेत्यभिभाषमाणः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखे साम्बुदशेषचन्द्रा निषेव वैदेहसुता बभूव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे अङ्गुलीयकप्रदानम् नाम 36 सर्गः।